शिवपञ्चशती कटाक्षशतकम्। मोहान्धकारनिवहं विनिहन्तुमीडे मूकात्मनामपि महाकवितावदान्यान् श्रीकाञ्चिदेशशिशिरीकृति जागरूकान् एकाम्रनाथ तरुणी करुणावलोकान् मातर्जयन्ति ममताग्रहमोक्षणानि माहेन्द्रनीलरुचिशिक्षणदक्षिणानि कामाक्षी कल्पितजगत्त्रयरक्षणानि त्वद्वीक्षणानि वरदानविचक्षणानि आनङ्गतन्त्रविधिदर्शितकौशलानाम् आनन्दमन्दपरिघूर्णितमन्धराणां तारल्यमम्ब तव ताडितकर्णसीम्नां कामाक्षी खेलति कटाक्षनिरीक्षणानां कल्लोलितेन करुणारसवेल्लितेन कल्माषितेन कमनीयमृदुस्मितेन मामञ्चितेन तव किञ्चन कुञ्चितेन कामाक्षी तेन शिशिरीकुरु वीक्षितेन साहाय्यकं गतवती मुहुरर्जुनस्य मन्दस्मितस्य परितोषितभीमचेताः कामाक्षी पाण्डवचमूरिव तावकीना कर्णान्तिकं चलति हन्तकटाक्षलक्ष्मीः हस्तं क्षणान्तयतु मे परितापसूर्यम् आनन्दचन्द्रमसमानयतां प्रकाशं कालान्धकारसुषमां कलयन् दिगन्ते कामाक्षी कोमलकटाक्षनिसागमस्ते ताटङ्कमौक्तिकरुचां कुरदन्तकान्तिः कारुण्यहस्तिपशिखामणिनाधिरूढः उन्मूलयत्व शुभपादपमस्मदीयं कामाक्षी तावककटाक्षमतङ्गजेन्द्रः छायाभरेण जगतां परितापहारी ताटङ्करत्नमणितल्लजपल्लवश्रीः कारुण्यनाम विकिरन्मकरन्दजालं कामाक्षी राजति कटाक्षसुरद्रुमस्ते सूर्याश्रयप्रणयिनी मणिकुण्डलांसु लौहित्यकोकनदकाननमाननीया यान्ति तव स्मरहराननकान्तिसिन्धुं कामाक्षी राजति कटाक्षकलिन्दकन्या प्राप्नोति यं सुकृतिनं तव पक्षपातात् कामाक्षी वीक्षणविलासकलापुरन्ध्री सद्यस्तमेव किल मुक्तिवधूर्वृणीते तस्मान्नितात मनयोरिदवैकमत्यम् यान्ति सदैव मरुतामनुकूलभावं भ्रूवल्लिशक्रदनुरुल्लसितारसार्द्रा कामाक्षी कौतुकतरङ्गितनीलकण्ठा कादम्बिनीव तव भाति कटाक्षमाला गङ्गाम्बसि स्मितमये तव नात्मजेव गङ्गाधरो रसिनवोत्पलमालिके वा वक्त्रप्रभा सरसि शैवलमण्डलीव कामाक्षी राजति कटाक्षरुचिच्छटाते संस्कारतः किमपि कन्दलितान् रसज्ञान् केदारसीम्नि सुधियामुपभोगयोग्यान् कल्याणसूक्तिलहरीकलमाङ्कुरान्नः कामाक्षी पक्ष्मलयतु त्वदपाङ्गमेघः चाञ्चल्यमेव नियतं कलयन् प्रकृत्या मालिन्यभूश्रुतिप्रथाक्रमजागरूकः कैवल्यमेव किमु कल्पयते न तानां कामाक्षी चित्रमपि ते करुणाकटाक्षः
सञ्जीवने जननिचूतशिलीमुखस्य सम्मोहने शशिकिशोरकशेखरस्य संस्तम्भने च ममताग्रहचेष्टितस्य कामाक्षी वीक्षणकला परमौषधन्ते नीलोऽपि रागमधिकं जनयन् पुरारेः लोलोऽपि भक्तिमधिकां दृढयन्नराणां वक्रोऽपि देवि नमतां समतान् वितन्वन् कामाक्षी नृत्यतु मयि त्वदप्पाङ्गपातः कामद्रुहो हृदययन्त्रणजागरूका कामाक्षी चञ्चलदृगञ्चलमेखला ते आश्चर्यमम्ब भजतां झटिति स्वकीयसम्पर्का एव विधुनोति समस्तबन्धान् कुण्ठीकरोतु विपदं मम कुञ्चितभ्रूः चापाञ्चितहृदविदेह भवानुरागः रक्षोपकारमनिशं जनयन् जगत्यां कामाक्षी राम इव ते करुणाकटाक्षः श्रीकामकोटिशिवलोचनशोषितस्य शृङ्गारबीजविभवस्य पुनः प्ररोहे प्रेमाम्बसाद्रमचिरात् प्रचुरेण सङ्के केदारमम्ब तव केवलदृष्टिपातं माहात्मसेवधिरसौ तव दुर्विलङ्घ्या संसारविन्ध्यगिरिकुण्ठनकेलिचुञ्चुः धैर्याम्बुधिं पशुपते चुलुकीकरोति कामाक्षी वीक्षणा विजृम्भणकुम्भजन्मा पीयूषवर्षशिशिरा स्फुटदुत्पलश्रीमैस्त्रीनिसर्गमधुरा कृततारकाप्तिः कामाक्षी संसृतवती वपुरष्टमूर्तेः ज्योत्स्नायते भगवती त्वदपाङ्गमाला अम्बस्मरप्रतिभटस्य वपुर्मनोज्ञम् अम्भोजकाननमिवाञ्छितकण्टकाभं भृङ्गीव चुम्बति सदैव सपक्षपाता कामाक्षी कोमलरुचिस्त्वदपाङ्गमाला केशप्रभापटलनीलवितानजाले कामाक्षी कुण्डलमणिच्छविदीपशोभे शङ्खे कटाक्षरुचिरङ्गतले कृपाख्या शैलूषिका नटति शङ्करवल्लभे ते अत्यन्तशीतलमतं द्रयतु क्षणार्थम् अस्तोकविभ्रममनङ्गविलासकन्दम् अल्पस्मितादृतमपारकृपाप्रवाहम् अक्षिप्ररोहमचिरान्मयि कामकोटिः मन्दाक्षरागतरलीकृतिपारतन्त्र्यात् कामाक्षी मन्धरतरां त्वदपाङ्गडोलाम् आरुह्य मन्दमतिकौतुकसालिचक्षुः आनन्दमेति मुहुरर्थशशाङ्कमौळेः त्र्यम्बकं त्रिपुरसुन्दरि हर्म्यभूमिरङ्गं विहारसरसी करुणाप्रवाहः दासाश्च वासवमुखाः परिपालनीयं कामाक्षी विश्वमपि वीक्षणभूभृतस्ते वागीश्वरी सहचरी नियमेन लक्ष्मी भ्रुवल्लरी वसकरी भुवनानि गेहं रूपं त्रिलोकनयनामृतमम्ब तेषां कामाक्षी येषु तव वीक्षणपारतन्त्री माहेश्वरं झटिति मानसमीनमम्ब कामाक्षी धैर्यजलधौ नितरां निमग्नं जालेन शृङ्खलयति त्वदपाङ्गनाम्ना विस्तारितेन विषमायुद्धदासकोऽसौ उन्मध्यबोधकमलाकरमम्बजाड्यस्तम्भेरमं मम मनो विपिने भ्रमन्तं कुण्ठीकुरुष्व तरसा कुटिलाग्रसीम्ना कामाक्षी तावककटाक्षमहाङ्कुशेन उद्वेलितैस्तबकितैर्ललितैर्विलासैः
उत्थाय देवि तव गाढकटाक्षकुञ्जात् दूरं पलाययतु मोहमृगीकुलं मे कामाक्षी सत्वरमनुग्रहकेसरीन्द्रः स्नेहार्द्रितां वितलितोत्पलकान्तिचोरां जेतारमेव जगदीश्वरि जेतु कामः मानोद्धतो मकरकेतुरसौधुनीते कामाक्षी तावककटाक्षकृपाणवल्लीं स्रौतीं व्रजन्नपि सदा शरणिं मुनीनां कामाक्षी सन्ततमपि स्मृतिमार्गगामी कौटिल्यमम्ब कथमस्थिरतां च धत्ते चौर्यं च पङ्कजरुचां त्वदपाङ्गपातः नित्यं श्रुतेः परिचितो यतमानमेव नीलोत्पलं निजसमीपनिवासलोलं प्रीत्यैव पाठयति वीक्षणदेशिकेन्द्रः कामाक्षी किं तु तव काळिमसम्प्रदायं भ्रान्त्वा मुहुस्तबकितस्मितफेनरासौ कामाक्षी वक्तरुचिसञ्चयवारिरासौ आनन्दति त्रिपुरमर्दननेत्रलक्ष्मीम् आलम्ब्य देवि तव मन्दमपाङ्गसेतुम् श्यामा तव त्रिपुरसुन्दरिलोचनश्रीः कामाक्षी कन्दलितमेद्दुरतारकान्तिः ज्योत्स्नावती स्मितरुचापि कथं तनोति स्पर्धामहो कुवलयैश्च तथा चकोरैः कालाञ्जनं च तव देवि निरीक्षणं च कामाक्षी साम्यशरणिं समुपैति कान्त्या निःशेषनेत्रसुलभं जगदीषु पूर्वम् अन्यत्रिनेत्रसुलभं तु हि नाद्रिकन्ये धूमाङ्कुरो मकरकेतनपावकस्य कामाक्षी नेत्ररुचिनीलिमचातुरीते अत्यन्तमद्भुतमिदं नयनत्रयस्य हर्षोदयं जनयते हरिणाङ्कमौलेः आरम्भलेशसमये तव वीक्षणस्य कामाक्षी मूकमपि वीक्षणमात्रनम्रं सर्वज्ञता सकललोकसमक्षमेव कीर्तिस्वयं वर्णमाल्यवती वृणीते कालाम्बुवाह इव ते परितापहारी कामाक्षी पुष्करमधः कुरुते कटाक्षः पूर्वः परं क्षणरुचा समुपैति मैत्रीम् अन्यस्तु सन्ततरुचिं प्रकटीकरोति सूक्ष्मेऽपि दुर्गमतरेऽपि गुरुप्रसादः साहाय्यकेन विचरन् अपवर्गमार्गे संसारपङ्कनिचयेन पतत्यमूर्ते कामाक्षी गाढमवलम्ब्य कटाक्षयष्टिम् कामाक्षी सन्ततमसौ हरिनीलरत्नस्तम्भे कटाक्षरुचि कुञ्जमये भवत्याः बद्धोऽपि भक्तिनिगलैर्मम चित्तहस्ति स्तम्भं च बन्धमपि मुञ्चति हन्तचित्रं कामाक्षी कार्ष्णमपि सन्ततमञ्जनं च बिभ्रन्निसर्गतरलोऽपि भवत्कटाक्षः वैमल्यमन्वहमनं जनतां च भूयः स्थैर्यं च भक्तहृदयाय कथं ददाति मन्दस्मितस्तबकितं मणिकुण्डलां सुस्तोमप्रवालरुचिरं शिशिरीकृतासं कामाक्षी राजति कटाक्षरुचेः कदम्बम् उद्यानमम्ब करुणा हरिणेक्षणायाः कामाक्षी तावककटाक्षमहेन्द्रनीलसिंहासनं श्रितवतो मकरध्वजस्य साम्राज्यमङ्गलविधौ मणिकुण्डलश्रीः नीराजनोत्सवतरङ्गितदीपमाला
मातक्षणं स्नपयमान् तव वीक्षितेन मन्दाक्षितेन सुजनैरपरोक्षितेन कामाक्षी कर्मतिमिरोत्करभास्करेण श्रेयस्करेण मधुपद्युतितस्करेण प्रेमापगापयसि मज्जनमारचय्या युक्तस्मितां सुकृतभस्मविलेपनेन कामाक्षी कुण्डलमणिद्युतिभिर्जटालः श्रीकण्ठमेव भजते तव दृष्टिपातः कैवल्यदाय करुणारसकिङ्कराय कामाक्षी कन्दलितविभ्रमशङ्कराय आलोकनाय तव भक्तशिवङ्कराय मातर्नमोऽस्तु परतन्त्रितशङ्कराय साम्राज्यमङ्गलविधौ मकरध्वजस्य लोलालकाळिकृततोरणमाल्यशोभे कामेश्वरी प्रचलदुत्पलवैजयन्ती चातुर्यमेति तव चञ्चलदृष्टिपातः मार्गेण मञ्जुकचकान्तितमोवृतेन मन्दायमानगमना मदनातुरासौ कामाक्षी दृष्टिरयते तव शङ्कराय सङ्केतभूमिमचिरादभिसारिकेव व्रीडानुवृत्तिरमणीकृतसाहचर्या शैवालितां गळरुचा शशिशेखरस्य कामाक्षी कान्तिसरसीं तदपाङ्गलक्ष्मीः मन्दं समाश्रयति मज्जनखेलनाय